नमः श्रीयतिराजाय विवेकानन्दसूरये सच्चित्सुखस्वरूपाय स्वामिने तापहारिणे स्वामिने तापहारिणे। सा मे वाग्देवता निवसतु वदने सर्वदा सुप्रसन्ना। योऽन्तः प्रविश्य मम वाचमिमां प्रसुप्तां सञ्जीवयत्यखिलशक्तिधरस्वधाम्ना। अन्यांश्च हस्तचरणश्रवणत्वगादीन् प्राणान् नमो भगवते पुरुषाय तुभ्यम्। अजामेकां लोहितशुक्लकृष्णां बह्वीः प्रजाः सृजमानां नमामः। अजायेतां जुषमाणां भजन्ते जहत्येनां भुक्तभोगान् नुमस्तान्। कपिलाय नमस्तस्मै येनाविद्यो दधौ जगति मग्ने। कारुण्यात् सांख्यमयी नौरिव विहिता प्रतरणाय। सनकश्च सनन्दश्च तृतीयश्च सनातनः कपिलश्चासुरिश्चैव वोढुः पञ्चशिखस्तथा। सप्तैते ब्रह्मणपुत्राः सप्त प्रोक्ता महर्षयः। कपिलाय महामुनये मुनये तस्य शिष्याय तस्य चासुरये। पंचशिखाय तथेश्वर कृष्णाय ते नमस्यामः। ओम नमः कपिलादिभ्यः सांख्य संप्रदाय कर्तृभ्य ऋषिभ्यो नमो महद्भ्यो गुरुभ्यः। ह्यः भगवतः कपिलस्य परिचयं समुपस्थाप्य ततः अग्रे सांख्य दर्शनस्य आचार्य परंपरा विषये आलोचितम् अस्माभिः। तत्रैव सांख्य दर्शनस्य ये आचार्याः भवन्ति तत्विषये विविध टीकासु पुराणेषु इतिहासादिषु यादृशं वर्णनं लभ्यते तद्विषये चर्चा कृता। एवं तत्र परंपरा अस्माभिः ज्ञायते। विशेषतः सांख्य दर्शनस्य ये अधिकृताः प्रामाणिकाः ग्रन्थाः सन्ति सांख्यकारिकादयः तत्र एवं वर्ण्यते। भगवान् कपिलः मनुष्याणां अस्मिन् संसार समुद्रे निमज्जतां समुद्धाराय भगवतः विष्णोः अवतारः। सः अस्य व्यक्ताव्यक्तज्ञ विज्ञानस्य सर्वविध दुःख निवृत्तेर्हेतुभूतस्य उपदेशम् अकार्षीत् स्वजनन्यै देवहूतये। ततः परम् अन्येभ्यः अपि तस्य शिष्येभ्यः इमानि तत्त्वानि तेन उपदिष्टानि। तानि तत्त्वानि कपिलस्य शिष्यः आसुरिः आसुरेः सकाशात् भगवता पंचशिखेन
प्राप्तानि। आसुरिः भगवतः कपिलस्य सकाशात् एतानि तत्त्वानि श्रुत्वा साधनेन आत्मतत्त्वं विज्ञाय तानि श्रुतानि तत्त्वानि भगवते पंचशिखाय उपादिशत् इति महाभारते लभ्यते। तत्र यथा वर्णनं ह्यः अस्माभिः दृष्टं, सहस्रवर्षात्मक सत्रे क्वचित् उपस्थाय इष्टिमन्त्रेण उपदेशेन च समधिगत तत्त्वः आसुरिः पंचशिखाय उपदेशम् अकरोत् इति। स च भगवान् पंचशिखः अल्पशब्दैः विधृतानि तानि तत्त्वानि जनेभ्यः सामान्येभ्यः विस्तीर्णतया प्रतिपादितवान्। एवं सांख्य परंपरायां सिद्धान्तः श्रूयते, भगवान् पंचशिख एव वस्तुतः ऐदं प्राथम्येन सांख्यस्य सूत्राणि रचयामास। एतादृशस्य वचनस्य पृष्ठतः बलम् एवमस्ति, सम्प्रति प्राप्यमानेषु सर्वेषु सांख्यग्रन्थेषु सांख्यकारिका एव प्राचीनतमा भवति। तत्र सांख्यकारिकायाः व्याख्यानावसरे विविध व्याख्यातारः, प्राचीनाः व्याख्यातारः, अपि च योगदर्शनस्य व्याख्यानावसरे योगव्याख्यातारः विविधस्थानेषु भगवतः पंचशिखस्य वचनानि नामग्राहम् उद्धरति। यथाह भगवान् पंचशिखः इत्येवं रूपेण भगवतः पंचशिखस्य नामोच्चारण पूर्वकं विविध वचनानि उदाह्रियन्ते। तस्मादिदं ज्ञायते यत् भगवतः पंचशिखस्य कश्चित् ग्रन्थः आसीत्, यः ग्रन्थः प्रायः एभिः व्याख्याकारैः न दृष्टः अथवा अंशतः दृष्टः। यथा यदि पूर्णग्रन्थः दृष्टः स्यात् तर्हि तस्यैव व्याख्यानम् एभिः कृतं स्यात्। अस्मिन् विषये पुनः वयम् अग्रे चर्चां करिष्यामः। किंतु भगवान् पंचशिखस्तावत् कंचन ग्रंथं रचयामास, स एव ग्रंथः वस्तुतः कपिलस्य यथार्थम् उपदेशं तत्र पूर्णतया संगृह्णाति स्म इति अस्माभिः कल्पयितुं शक्यते। अतः सांख्यकारिकाकारः अपि स्वकारिकायां वदति, आसुरिः पंचशिखाय इमान् उपदेशान् प्रादात्, तेन च बहुधा कृतं तन्तमिति। तेन बहुधा इदं तन्त्रं प्रतिपादितम् इत्युक्ते महता ग्रन्थेन अथवा बहूनां जनानाम् उपकाराय इत्येवम् उभयथा व्याख्यानं क्रियते व्याख्याकर्तृभिः। स एव सांख्य सिद्धान्तः पारंपर्येण शिष्य परंपरा क्रमेण भगवता ईश्वर कृष्णेन संप्राप्तः। स च अमुभिः सप्ततिकारिकाभिः तं सांख्य दर्शनं संक्षिप्ततया प्रतिपादयति।
अतः इदानीं वयं सांख्यकारिका ग्रन्थस्य सामान्य परिचयं पश्यामः। अस्याः कारिकायाः सांख्यकारिका इति नामानि, यद्यपि अयं ग्रन्थः सांख्यकारिका नामधेयः इति ग्रंथकारेण भगवता ईश्वरकृष्णेन कुत्रापि न उल्लिखितम्। स केवलं कारिका इत्येव तत्र वदति। किन्तु सांख्य सिद्धांत प्रतिपादिकाः इमाः कारिकाः सन्ति इति कृत्वा अयं ग्रन्थः सांख्यकारिका इति नाम्ना प्रसिद्धः अभवत्। अस्य ग्रन्थस्य अन्य नामानि श्रूयन्ते। सुवर्ण सप्ततिः इति नाम श्रूयते, सांख्य सप्ततिः इत्यपि नाम श्रूयते। यद्यपि प्राप्तेषु ग्रन्थेषु सर्वत्र सप्ततिः एव कारिकाः इति न, द्विसप्ततिकारिकाः प्रायः लभ्यन्ते। अथापि सप्ततौ कारिकासु एव प्रायः ग्रन्थस्य विषयः पूर्णतां गच्छति, सांख्य सिद्धान्ताः पूर्णतां गच्छन्ति इति कृत्वा सप्ततिकारिकाः इति सामान्य व्यवहारः। आसां सप्ततेः कारिकाणां छन्दः भवति आर्या छन्दः। आर्या इति वृत्तं नास्ति, मात्रा छन्दः इत्युक्ते मात्राणां परिगणनेन इदं छन्दः उपकल्प्यते। यस्याः पादे प्रथमे 12 मात्रास्तथा तृतीयेपि 18 द्वितीये चतुर्दशे 15 सा आर्या इति लक्षणमस्ति। प्रथमपादे तृतीयपादे च 12 मात्राः, द्वितीयपादे 18, चतुर्थपादे 15 मात्राः सम्भवन्ति। तादृश मात्राच्छन्दसा आर्याच्छन्दसा इमाः कारिकाः रचिताः सन्ति। किमस्यां कारिकायां विचारितम् इति चेत् तत्र उच्यते षष्टिपदार्थी। षष्टिपदार्थी इत्युक्ते षष्टेः पदार्थानां समाहारः। षष्टिः पदार्थाः अत्र विचारिताः सन्ति, उपस्थापिताः सन्ति। के ते षष्टिपदार्थाः? तद्विषये योगसूत्रस्य किञ्चित् व्याख्यानमस्ति, राजवार्तिकम् इति। राजवार्तिकग्रन्थे षष्टिपदार्थी वर्ण्यते श्लोकाकारेण। प्रधानास्तित्वमेकत्वम्, अर्थवत्वमथान्यता, पारार्थ्यञ्च तथानैक्यम्, वियोगो योग एव च, शेषवृत्तिरकर्तृत्वं मौलिकार्थात् स्मृतादश, विपर्यय पंचविधस्तथोक्ता नवतुष्टयः, करणानाम् असामर्थ्यम् अष्टाविंशतिधा मतम् इति षष्टिः पदार्थानाम् अष्टाभिः सह सिद्धिभिः इति कारिका अथवा श्लोकाः। एतेषु श्लोकेषु षष्टि पदार्थानां विचारः, नामोल्लेखः, उद्देशः क्रियते। सांख्यकारिकायाम् एतेषां षष्टेः पदार्थानां विस्तरेण विचारः कृतः वर्तते। कथमस्ति षष्टिपदार्थाः? प्रधानास्तित्वम्। अत्र प्रधानस्य प्रधानपदं सांख्यदर्शने प्रकृतिपरं, प्रकृतेः नामान्तरमस्ति प्रधानम् इति।
प्रकृतेः सत्वं, प्रधानस्य सत्वम् अत्र उपस्थाप्यते। प्रधानं प्रकृतिः अस्ति। प्रकृतिः यथा दर्शनान्तरेषु वर्तते, प्रकृतेः असत् अथवा प्रकृतिः सत् इति वक्तुं न शक्यते, तथा न प्रकृतिः सत्, प्रकृतेः अस्तित्वं वर्तते। अत्र प्रकृतेः अस्तित्वम् एव न प्रतिपिपादयिषितम्, अपि च पुरुषस्यापि अस्तित्वं केचन दर्शनान्तरे तन्त्रान्तरे विशेषतः चार्वाकाः पुरुषस्य आत्मनः अस्तित्वं नाङ्गीकुर्वन्ति। अतः अत्र प्रधानपदं पुरुषस्य अपि उपलक्षणं भवति। उपलक्षणम् इत्युक्ते यत् आत्मानमपि बोधयति, अन्यदपि बोधयति। यथा इदानीम् अत्यन्तं प्रसिद्धम् उदाहरणमस्ति, प्रायः सर्वे जानन्ति, काकेभ्यो दधि रक्ष्यतामिति प्रयोगः। माता पुत्राय आदिशति, भो पुत्र अत्र दधि वर्तते, इदं दधि काकेभ्यः रक्ष इति। तर्हि पुत्रः दधि रक्षति, काकः आगच्छति चेत् काकं दध्नः वारयति, यथा काकः दधि न स्पृशेत्। तर्हि यदि मार्जारः वा शुनकः वा आगच्छति, दधि भोक्तुम् इच्छति, तर्हि मार्जारं वारयति वा शुनकं वारयति वा इत्युक्ते मार्जारशुनकादीनपि वारयति। किन्तु काकेभ्यः दध्नः रक्षणाय आदेशः कृतः, कथं शुनकमार्जारादिभ्यः अपि वारणं तेन सिद्ध्यति इति चेत् तत्र काकपदम् उपलक्षणम् इति उच्यते। कीदृशम् उपलक्षणं नाम स्वबोधकत्वे सति स्वेतरबोधकत्वम् उपलक्षणत्वम् इति लक्षणम् उच्यते। स्वबोधकत्वे सति स्वेतरबोधकत्वम्। काकशब्दः स्वं नाम काकशब्दस्य यः अर्थः वायसः तमपि बोधयति, तद् अतिरिक्तं तद् इतरम् अपि शुनकमार्जारादिं बोधयति। अतः एवं तत्र परंपरायां विचारः क्रियते, काकपदस्य दध्युपघातके लक्षणा अथवा दध्युपघातकानाम् उपलक्षणं काकपदम्। दध्नः उपघातकाः ये ये सन्ति, काकः, मार्जारः, शुनकः, शकुनः, यः कोऽपि भवितुमर्हति, यतः दधि नष्टं स्यात्, येन दध्नः हानिः स्यात्, तादृशेभ्यः दध्युपघातकेभ्यः सर्वेभ्यः अपि दध्नः रक्षणं तत्र इष्टम्। तेन काकपदं दध्युपघातकानाम् उपलक्षणम्। एवं अत्र प्रधानास्तित्वम् इति शब्दे अपि प्रधानपदं पुरुषस्य उपलक्षणम्। तन्नाम प्रधानस्य अस्तित्वं पुरुषस्य च अस्तित्वम्। किं विवक्षितं? प्रधानम् अस्ति, प्रधानं पुरुषः अस्ति इत्युक्ते अस्तित्व शब्देन अत्र नित्यत्वं विवक्षितम्। प्रधानं पुरुषश्च उभौ अपि नित्यौ भवतः इति अस्मिन् ग्रन्थे अस्यां कारिकायां प्रतिपाद्यते। अथवा सांख्य दर्शनस्यापि प्रतिपाद्यः विषयः स एव भवति। प्रधानः पुरुषश्च नित्यौ, प्रधानं पुरुषश्च नित्यौ। अत्र सांख्यकारिकायां 15-16 कारिकयोः
प्रधान पुरुषयोः नित्यता प्रतिपाद्यते। प्रधानास्तित्वम् एकत्वम् एकत्वं प्रतिपाद्यते। कस्य एकत्वं? प्रधानस्य एकत्वं। प्रकृतिः प्रधानम् एकमेव, तस्य भेदः नास्ति, नानात्वं नास्ति, तत् प्रतिपाद्यते। प्रकृतेः एकत्वं प्रतिपाद्यते। तदपि पंचदश षोडश कारिकयोरेव। अर्थवत्वम् अर्थवत्वम् इत्यस्य तात्पर्यमस्ति नाना फलजनकत्वं। तत्र कारिकां यदि भवन्तः पश्यन्ति तत्र अस्ति प्रतिप्रतिगुणाश्रय विशेषात् परिणामतः सलिलवद् इत्यादि। एका एव प्रकृतिः, प्रधानम् एकमेव, किन्तु बहुविधान् अर्थान् सा सृजति, अथवा तत्प्रधानं बहुविधान् अर्थान् स्रष्टुं समर्थम्। तस्मात् तस्य अर्थवत्वं प्रतिपाद्यते। अर्थवत्वम् इत्यस्य नाना फलजनकत्वम् इति तात्पर्यम्। षोडश कारिकायाम् उच्यते परिणामतः सलिलवत् प्रतिप्रतिगुणाश्रय विशेषात्। तत्रैव यदा तां कारिकां पठिष्यामः तदा विस्तरेण चर्चापि भविष्यति। एवञ्च प्रधानास्तित्वमेकत्वम् अर्थवत्वम् अनेकता अथान्यता। अन्यता अन्यता शब्दस्य विषये अस्माभिः पूर्वमपि चर्चा कृता। सत्वपुरुषान्यता ख्यातिः इति विचारावसरे अन्यता इत्युक्ते अन्यस्य भावः इत्युक्ते भेदः। कीदृशः भेदः उच्यते? पुरुषात् प्रकृतेः भेदः उच्यते। पुरुषात् प्रकृतिः भिन्ना, अयं विषयः विचार्यते। सप्तदश कारिकायाम् एतद् विषये चर्चा प्रवर्तिष्यते। अपि च पारार्थ्यम्, प्रकृतिः परार्था भवति। परार्था भवति इत्युक्ते अन्यस्य भोगाय भवति। प्रकृतेः स्वकीयं प्रयोजनं किमपि नास्ति, स्वयं किमपि न भुंक्ते। प्रकृतिः परार्था भवति। सांख्य दर्शने एवं परंपरा एवं संप्रदायः पुरुषः चेतनः, प्रकृतिः जड़ा भवति। तस्मात् यद्यपि एवं व्यवहारः प्रकृतिः सृजति इति वयं वदामः, किन्तु वस्तुतः प्रकृतेः सर्जन शक्तिर्नास्ति। प्रकृतिः न सृजति, तर्हि सृष्टिः कथं प्रवर्तते इत्यादि तद्विषये चर्चा अग्रे प्रवर्तिष्यते। वस्तुतः प्रकृतिः न सृजति। प्रकृतिः नाम प्रकृतेः स्वरूपम् एवं उच्यते सत्वरजस्तमसां साम्यावस्था इति उच्यते। यदा साम्यं नश्यति, सत्वरजस्तमसां वैषम्यम् उपस्थाप्यते, तदा एव यः परिणामः भवति प्रकृतेः स एव सृष्टिरिति उच्यते। तस्मात् प्रकृतिः सृजति इति नास्ति, प्रकृतेः परिणामः एव सृष्टिः। स च परिणामः पुरुषस्य भोगाय। एवं अनैक्यम् अथानैक्यम् इत्यस्य पारार्थ्यम् अथानैक्यम्। अनैक्यं नाम एकत्वाभावः। पुरुषाणां बहुत्वं प्रतिपाद्यते। आत्मा पुरुषः एकः न, बहवः पुरुषाः सन्ति।
अत्र अयमेकः विषयः अपि च प्रकृतेः नित्यत्वम् अनयोः द्वयोः विषययोः विशेषतः सांख्यैः सह वेदान्तिनां मुख्यः वादः। ततः परम् उच्यते वियोगः। अत्र पार्श्वे या संख्या लिखिता अस्ति, यथा अत्र 17 इति अस्ति, अनन्तरं परस्मिन् अत्र 17 इति अस्ति, परस्मिन् 18, एषा तु कारिकायाः संख्या वर्तते। 18 कारिकायाम् अयं विषयः विचारितः अस्ति इति तस्य निर्देशकम्। वियोगः, वियोगः नाम प्रकृति पुरुष विवेकः। प्रकृतेः पुरुषस्य दूरत्वं, तयोः संयोग नाशः, भिन्नतया ज्ञानम्। एवं संयोगः पारार्थ्यम् अथानैक्यं वियोगो योग एव च इति उच्यते। योग शब्देन अत्र संयोगः, प्रकृति पुरुषयोः संयोगः, प्रकृति पुरुषयोः संयोगः उच्यते पंगवन्धवत् संयोगः इति उच्यते। यथा कश्चन पंगुः कश्चन अंधः, एकः चलितुम् असमर्थः अन्यः द्रष्टुम् असमर्थः, उभयोः मेलनेन चलनं दर्शनमिति उभयं संभवति। तथा प्रकृति पुरुषयोः संयोगो भवति इति तद्विषये विचारः भविष्यति। शेषवृत्तिः, शेष शब्दस्य अंगम् इत्यर्थः। इदानीं त्रैगुण्यं यद् वर्तते, सत्त्वरजस्तमो रूपाः ये त्रयो गुणाः, तेषां गुणानां प्रकृतेः अंगत्वम् अत्र प्रतिपादितं भविष्यति। एते त्रयः अपि गुणाः प्रकृतेः एव अंगम्। अकर्तृत्वम्, कर्तृत्वाभावः, पुरुषः किमपि न करोति इति तत् प्रतिपाद्यते। पुरुषस्य कर्तृत्वं नास्ति। तद ऊनविंशः कारिकायाम् उच्यते पुरुषः भोक्ता भवति, मध्यस्थो भवति, किन्तु कर्ता न भवति। भोक्तृत्वं, माध्यस्थ्यं, कैवल्यं पुरुषस्य प्रतिपाद्यते, अकर्तृत्वं च। एते दश पदार्थाः मौलिक पदार्थाः, मूलतः इमे दश पदार्थाः अत्र प्रतिपाद्यन्ते। मौलिकार्थाः स्मृता दश। एतद् राजवार्तिक ग्रन्थे वर्तते। राजवार्तिकं तावत् भोजराजस्य इति वदन्ति। तर्हि दश पदार्थाः एतावता उक्ताः। इदानीम् इतोपि 50 पदार्थाः सन्ति। केते 50 पदार्थाः इत्युक्ते पंचविधः विपर्ययः इति उच्यते। एतेषां पंचविपर्ययाणां योगशास्त्रे क्लेशः इति संज्ञा। अविद्या स्मिता रागद्वेषाभिनिवेशा पंच क्लेशाः इति तत्र। अत्र एतेषां पंचानां विपर्ययः इति संज्ञा, किन्तु अविद्या अस्मिता इत्येवं रूपेण यत् नाम वर्तते तदपेक्षया अन्यानि नामानि अत्र उल्लिख्यन्ते। मोहः, महामोहः, तामिश्रम्, अन्धतामिश्रम्, एवं रूपेण एतेषामेव अविद्या अस्मितादीनामेव तत्र संज्ञान्तरं क्रियते। तेषां मेलयित्वा संकलय्य विपर्ययः इति संज्ञा। नवतुष्टयः,
प्रकृति उपादानं कालः भाग्यम। अत्र या प्रकृतिरिति उच्यते सा प्रकृतिः प्रधानात् भिन्नं सत्वरजस्तमसां साम्यावस्था प्रकृतिः इति यदुक्तं तदपेक्षया भिन्ना एषा प्रकृतिः, तद्विषये विचारः तत्र प्रवर्तिष्यते। उपादानं कालः भाग्यम अपि च शब्दादि विषय पंचक वैराग्यम इति नवतुष्टयः इति उच्यते। शब्दादि पंच विषयाः एतद्वयं जानीमः। पंच ज्ञानेन्द्रियाणां विषयाः पंच सन्ति। श्रोत्रस्य शब्दः, नेत्रस्य रूपं, त्वचः स्पर्शः, रसनायाः रसनं रसः, अपि च घ्राणस्य गन्धः। एभ्यः पंच विषयेभ्यः वैराग्यं, पंचविध वैराग्यम्, अपि च उपादानं कालः भाग्यं प्रकृतिः एवं आहत्य नवतुष्टयः। एवं आहत्य 24 पदार्थाः। अग्रे सन्ति 28 अशक्तयः। करणासामर्थ्यम् इति तत्र श्लोके उक्तं। करणानाम् असामर्थ्यम् 28 मतमिति। करणासामर्थ्यं, करणानाम् असामर्थ्यम्। कथम? 11 इंद्रियाणि। करण शब्देन इंद्रियमुच्यते। 11 इंद्रियाणि। 11 इंद्रियाणाम् 11 विधम इंद्रिय वैकल्यम। 11 इंद्रियाणि कानि? पंच ज्ञानेन्द्रियाणि, पंच कर्मेन्द्रियाणि, मनः एवं आहत्य 11 इंद्रियाणि। तेषाम् इंद्रियाणाम् असामर्थ्यम्, अशक्तिः, वैकल्यम् 11। अपि च 17 विधं बुद्धि वैकल्यम्। बुद्धेः 17 वैकल्यानि भवितुमर्हन्ति। एवं आहत्य 28 असामर्थ्यम्। ततः 52 पदार्थाः अत्र उक्ताः। 8 सिद्धयः। इदानीं प्रायः अष्टसिद्धिपदेन अणिमा, गरिमा, लघिमा इत्यादीनां विचारः उपस्थाप्यते। विभूतिपादे योगसूत्रे तेषां विचारः कृतः, किन्तु अत्र सिद्धिपदेन ऊह शब्दोऽध्ययनं दुःखविघातास्त्रयः सुहृत्प्राप्तिः दानम् इति अष्टसिद्धयः उक्ताः। तेषां विचारः प्रवर्तिष्यते। ऊहः शब्दः, अध्ययनं, दुःख विघाताः। दुःखं त्रिविधं, तेषां विघातः अपि त्रिविधः। एवं ऊह शब्दः, अध्ययनं त्रीणि, त्रिविध दुःख विघातः त्रीणि, आहत्य 6, सुहृत् प्राप्तिः 7, दानं 9, एवं आहत्य 6 पदार्थाः अत्र विचारिताः सन्ति। अतः सांख्य शास्त्रस्य 6 तंत्रमित्यपि नामान्तरं कल्पयन्ति। तंत्र्यते व्युत्पाद्यते मोक्ष साधनम् इति तंत्रम्। एषां 6 पदार्थानां ज्ञानेन मोक्षः संभवति इति कारणेन एतत् 6 तंत्रम् इति उच्यते। एतावता सांख्य कारिका ग्रंथस्य किंचित परिचयः, अपि च तत्र विचार्यमाणाः ये पदार्थाः सन्ति, 6 पदार्थाः, तेषामपि किंचिदिव उद्देशमात्रं परिचयः दत्तः, लक्षणादिकं न उक्तम्। अग्रे विचारं प्रवर्तयिष्यामः। तत्र मध्ये किंचित विरामं स्वीकृत्य यदि कस्यचित् किमपि प्रष्टव्यमस्ति पृच्छन्तु, ततः अग्रे पुनः अनुवर्तयिष्यामः।
महोदय श्रूयते वा? श्रूयते, वदतु। महोदय साङ्ख्यसूत्राणि सर्वादौ केन रचितानि? तत्र एवम् उच्यते, भगवतः कपिलस्य सूत्राणि आसन् इति केचन वदन्ति, किन्तु आम्। तानि सूत्राणि प्रायः व्याख्याकर्तृभिः अपि न दृष्टानि। भगवान् पञ्चशिखः एव यं ग्रन्थं रचितवान्, तं ग्रन्थं कदाचित् अंशतः केनचित् दृष्टानि अथवा कैश्चित् दृष्टानि। इदानीं वयम् अग्रे अस्मिन् विषये चर्चां प्रवर्तिष्यामः। इदानीं साङ्ख्यसूत्रमिति नाम्ना यानि सूत्राणि प्राप्यन्ते तानि कपिलप्रोक्तानि सूत्राणि न सन्ति। तद् वस्तुतः पुनर्निर्मितमस्ति, रीकन्स्ट्रक्शन् अस्ति। तदग्रे किञ्चित् अग्रे एव वयं तस्य विषये विस्तरेण चर्चां करिष्यामः। अस्तु महोदय। अन्यस्य कस्यचित् कोऽपि प्रश्नः, शङ्का किमपि अस्ति चेत् पृच्छन्तु। एवं तर्हि अग्रे गच्छेम। अस्याः सांख्यकारिकायाः बहूनि व्याख्यानानि उपलभ्यन्ते। तत्र सर्वापेक्षया प्रधानं व्याख्यानमस्ति श्रीमद्वाचस्पतिमिश्र प्रणीता सांख्यतत्त्वकौमुदी इति व्याख्या। सांख्यतत्त्वकौमुदी, सांख्यतत्त्वानां कौमुदी इव प्रकाशिका। कौमुदी इति शब्दस्य ज्योत्स्ना इति अर्थः। चन्द्रस्य प्रकाशः, चन्द्रस्य किरणाः। यथा चन्द्रकिरणैः अन्धकारस्य अपगमो भवति, किन्तु यथा सूर्यस्य किरणेन संतापः जायते, सम्प्रति अस्मिन् काले तु सूर्यस्य किरणेन संतापः नास्ति, आनन्दः एव भवति, किन्तु सामान्यतः ग्रीष्मकाले यथा सूर्यकिरणः तापदायकः भवति। अत्र सांख्यतत्त्वकौमुदी तद्वत् नास्ति। ज्योत्स्ना इव अंधकारम् अपगमयति किन्तु संतापं न जनयति, तादृशी व्याख्या भगवता वाचस्पतिमिश्रेण प्रणीता। अस्य विषये एवं विस्तारः अथवा किंचित् एवं चर्चा अपेक्षिता वर्तते। इदानीं वाचस्पतिमिश्रपादाः सर्वतंत्र स्वतंत्राः अथवा सर्वतंत्र पारावारिणः इति उच्यते। सर्वेषु तंत्रेषु, तंत्रपदेन अत्र मोक्ष परक शास्त्राणि इत्युक्ते यदस्माभिः दर्शनमिति पदेन व्याख्यायते। भगवता वाचस्पतिमिश्रेण षण्णामपि दर्शनानां व्याख्यानम् उपस्थापितम्। यथा वेदांतानां, वेदांतसूत्राणां भामती इति नाम्ना भगवतः शंकराचार्यस्य भाष्यस्य टीका तैः विरचिता।
न्यायस्य न्यायवार्तिक तात्पर्य टीका इति ग्रंथः तेन विरचितः। योगसूत्राणां यद् व्यासभाष्यमस्ति तस्य तत्त्ववैशारदी इति नाम्ना व्याख्यानम् उपस्थापितम्। एवं रूपेण षण्णामपि दर्शनानां तेन षड् ग्रन्थाः विरचिताः सन्ति। अत्र तस्य षड् दर्शन टीकाकर्तृत्वं सांख्यदर्शनस्य टीकां न करोति चेत् न संभवति खलु। तर्हि सांख्यदर्शने तेन कः ग्रन्थः रचितः? सांख्यदर्शने सांख्यकारिकाणां टीका तेन विरचिता वर्तते। अत्र अयं विशेषः सर्वत्र सूत्राणां यद् मुख्यं भाष्यमस्ति तस्य भाष्यस्य एव तेन व्याख्यानं कृतमस्ति। यथा यथा उक्तमेव न्यायशास्त्रे न्यायतात्पर्य टीका तत्र न्यायवार्तिकानाम् उपरि तस्य टीका कृता वर्तते। एवं मीमांसा ग्रंथे तत्वबिन्दुः इति नाम्ना तेन ग्रंथः कृतः अस्ति। वेदान्ते शांकर भाष्यस्य उपरि तेन भामती इति टीका रचिता वर्तते। तथैव सांख्यशास्त्रे कस्मिन् ग्रंथे तेन टीका रचिता? सांख्यशास्त्रे सांख्यकारिकाणाम् उपरि तेन टीका रचिता। तस्य इदं तात्पर्यं तस्य काले सांख्य दर्शनस्य सिद्धांत प्रतिपादकः मुख्यः ग्रंथः अयं सांख्यकारिका ग्रंथ एव आसीत्। इत्युक्ते तेन सांख्यस्य सूत्राणि नैव उपलब्धानि, किन्तु सांख्यकारिकायाः व्याख्यानावसरे अपि योगसूत्राणां व्याख्यानावसरे अपि तत्त्ववैशारदी ग्रंथे अन्यत्रापि ततः तेन बहुत्र भगवतः पंचशिखस्य उल्लेखः विहितः वर्तते। यथा सांख्यकारिकायाः प्रथम कारिका द्वितीय कारिकायाः व्याख्याने दृष्टवदानुश्रविकः सहि अविशुद्धिक्षयातिशययुक्तः इति कारिकायाः व्याख्यानावसरे यथाह भगवान पंचशिखः स्वल्पसंकरः सपरिहार सप्रत्यवमर्शः इति एकं वचनं तेन लिखितम्। तत्तु भगवतः पंचशिखस्य नामोल्लेख पुरस्सरं तेन इदं वचनं पंचशिखाचार्याणां वर्तते इति उच्यते। इत्युक्ते भगवतः पंचशिखस्य ग्रंथस्य भागः तेन दृष्टः। कथं दृष्टः स्यात् इति विषयेपि विचारः आवश्यकः। एवं भवितुमर्हति यत् भगवता पंचशिखेन विरचितः यः ग्रन्थः तस्य अंशः तेन दृष्टः स्यात्, अर्धभागः अथवा कश्चन भागः, अथवा वाचस्पतिमिश्राणां काले ये अन्ये ग्रन्थाः आसन्, सांख्यस्य एव न अन्यान्य दर्शनस्य ग्रन्थाः अथवा अन्यान्य शास्त्रस्य ग्रन्थाः, तेषु ग्रन्थेषु क्वचित् भगवतः पंचशिखस्य वचनानि इतस्ततः उल्लिखितानि सन्ति। एवं सांख्य दर्शनस्य यानि सूत्राणि अपि च चार्वाक दर्शनस्य यानि सूत्राणि, चार्वाक सूत्राणि केन प्रणीतानि? कोऽपि उत्तरं वदति वा? चार्वाक सूत्राणि केन प्रणीतानि? यः कोऽपि अमूको भूत्वा वदतु। बृहस्पतिना इति श्रूयते तत् सत्यं।
आम सत्यम सत्यम उक्तम बृहस्पतिना चार्वाक सूत्राणि प्रणीतानि इति परंपरा वर्तते। इंद्रस्याभ्युदयाय असुराणां क्षयाय बृहस्पतिः इमानि चार्वाक सूत्राणि प्रणीतवान् इति उच्यते। किंतु बृहस्पति प्रणीतानि तानि सूत्राणि अथवा बार्हस्पत्यं यच्चार्वाक दर्शनम तत् संप्रति कालगर्भे विलुप्तमस्ति। तानि सूत्राणि न लभ्यन्ते, किंतु विविध ग्रंथेषु बार्हस्पत्यं सूत्रमिति नाम्ना कानिचन सूत्राणि लभ्यन्ते दृष्टानि। यथा उदाहरणार्थं वरमद्य कपोतश्वो मयूराद् इति एकं सूत्रं, तद् बृहस्पति प्रणीतं सूत्रम् इति उच्यते। एतादृशानि कानिचन चार्वाक सूत्राणि बृहस्पतिना प्रणीतानि तत्र तत्र ग्रंथान्तरेषु दृश्यन्ते। एवंच प्रसंगतः इदमपि अयमपि एक प्रश्नः, चार्वाकाणां यथा इदानीं विभिन्न दर्शनस्य विविध ग्रंथाः लभ्यन्ते, तथैव चार्वाकाणां कश्चन ग्रंथः प्राचीनः लभ्यते वा? कोऽपि जानाति वा? न ज्ञायते। यः कोऽपि? तथा न श्रुतमस्ति, न ज्ञायते। आबिर? अरूपम? अरूपम जानाति वा? एक एव ग्रंथः लभ्यते, जयराशि भट्ट प्रणीतः तत्वोपप्लव सिंहः इति तस्य ग्रंथस्य नाम। तत्वोपप्लव सिंहः इति ग्रंथः जयराशि भट्ट प्रणीतः। तस्यापि ग्रंथस्य कुत्रचित् खंडितः पाठः उपलभ्यते, केषुचित् वाक्येषु पूर्णता न दृश्यते, नाम पाण्डुलिपयः एव तथा भग्नाः सन्ति। एवं यत्र नाम यस्मिन् प्रसंगे इदं अयं विचारः, वाचस्पति मिश्रस्य काले अपि सांख्य कारिका एव सांख्य दर्शन प्रतिपादकः प्रमुखः ग्रंथः आसीत्। वाचस्पति मिश्रेण कथंचित् भगवतः पंचशिखस्य कानिचन वचनानि दृष्टानि स्युः। तत्र उभयथा भवितुमर्हति इति अस्माभिः विचारितम्। एकं तु अन्यान्य ग्रंथेषु उल्लिखितानि पंचशिख सूत्राणि अथवा पंचशिखेन विरचितस्य ग्रंथस्य भग्नः पाठः तेन दृष्टः स्यात्। एवं सांख्य तत्व कौमुदी एव संप्रति सांख्यकारिकायाः उपलब्धासु टीकासु अत्यन्तं प्रधाना इति गण्यते। यतः तत्र प्रायः किमर्थम् एतस्य प्राधान्यम् इति विचार्यते चेत् अन्यानि अपि व्याख्यानानि सन्ति, किन्तु वाचस्पतिमिश्राणां सर्वतन्त्र पारावारिणानां काचन शैली वर्तते, परमत खंडन पुरस्सरं स्वमतोपस्थापनम्। सांख्य कारिका ग्रंथस्य अयम् इदं वैशिष्ट्यं। सांख्य कारिकायां कारिकाकाराः ईश्वर कृष्णपादाः स्वयमेव वदन्ति, अत्र षष्टितन्त्रं यद् विचार्यते तत्तु
परवादि खंडनम अविहाय एव इत्युक्ते परमत खंडनम अत्र न कृतं कारिका ग्रंथे। कारिकायां परमत खंडनम नास्ति, केवलं स्वमत प्रतिपादनमेव अस्ति, सांख्य सिद्धांत प्रतिपादनमेव वर्तते। किंतु तत्त्वकौमुदीकारस्तु एतासां कारिकाणां व्याख्यानावसरे परमतानि खण्डयन् सांख्यमतम् उपस्थापयति। तस्मात् अस्याः टीकायाः अत्यन्तं वैशिष्ट्यं वर्तते। किंतु एतदपेक्षया वाचस्पतिमिश्र प्रणीत सांख्य तत्व कौमुद्यपेक्षया प्राचीनाः अपि ग्रंथाः सन्ति, टीकाः सन्ति कारिकायाः एव। तत्र गौडपादेन कृतं भाष्यम् एकम्। अस्य भाष्यस्य वैशिष्ट्यमस्ति एतत्तु अत्यन्तम् अल्पाक्षरमस्ति। अल्पेन अल्पैः शब्दैः कारिकाणां व्याख्यानं प्रस्तुतं गौडपादैः। तस्य भाष्यस्य किमपि नाम अस्ति वा इति चेत् तस्य भाष्यस्य किमपि नाम न कृतं, केवलं भाष्यम् इत्येव तत्र तदुच्यते। गौडपादेन कृतं भाष्यम् इति कृत्वा तत् गौडपाद भाष्यम् इति तस्य व्यवहारः। एवमेव सांख्यकारिकाणां काचिद् वृत्तिः वर्तते। तस्याः वृत्तेः रचयिता तावत् माठरः। एवं माठरेण प्रणीता वृत्तिः इति कृत्वा सा माठर वृत्तिः इति तस्य विषये व्यवहारः। शंकराचार्य विरचिता जयमंगला टीका इति सांख्यकारिकायाः अपरा टीका वर्तते। एषा जयमंगला टीका बहु पूर्वमेव प्रकाशिता वर्तते, किंतु अयं यः जयमंगलाकारः शंकराचार्यः स एव शंकराचार्यः अद्वैत वेदांत भाष्यकर्ता वा इति विषये विचारादिकमपि कृतं। तत्र वैमत्यमस्ति। प्रायः एवम् उच्यते यत् अयं शंकराचार्यस्तावत् जयमंगलाकारः शंकराचार्यः तत्र अद्वैत वेदांत व्याख्या कर्तुः अपेक्षया भिन्न एव इति वदन्ति। केचन वदन्ति अस्य ग्रंथकारस्य नाम शंकराचार्यः नास्ति अपि च शंकरार्यः अस्ति इति विषये अपि विचारः कृतः अस्ति। अस्मिन् विषये यदि विस्तृतं ज्ञातुमिष्यते तर्हि वयमत्र समयाभावात् अस्मिन् विषये बहु विचारं न कुर्मः, किन्तु महामहोपाध्यायेन गोपीनाथ कविराज महोदयेन अस्याः जयमंगला टीकायाः किंचित् पुरोवाक् काचन लिखिता आसीत्। तत्र अस्मिन् विषये विस्तरेण चर्चा तेन विहिता वर्तते। स च ग्रन्थः 1926 मध्ये प्रकाशितः आसीत्। सम्प्रति अपि कुत्रचित् तस्य ग्रन्थस्य उपलब्धिः अस्ति, तत् द्रष्टुं शक्यते। अस्याः जयमंगला टीकायाः किंचित् वैशिष्ट्यं तु अस्ति एव, किन्तु प्रायः तत्त्वकौमुदी इव विस्तृता टीका इयं नास्ति, किन्तु भाष्यमिव अथवा माठरवृत्तिरिव अत्यन्तम् अल्पाक्षरमपि नास्ति। किंचित् विस्तृतैः शब्दैः अपि न, अत्यन्तं लघु शब्दैरपि न एषा व्याख्या उपस्थापिता वर्तते। न्यायशैल्या एव, नाम नव्यन्यायशैल्या एव अस्याः एषा व्याख्या प्रणीता वर्तते। अनन्तरं
सांख्य सप्तति वृत्तिः इति नाम्ना वृत्तिद्वयम् उपलब्धमासीत् वटोदरस्थिते, वरोदा इति वदामः अथवा वडोदरा इति वदामः, वटोदरस्थित ओरिएंटल रिसर्च इंस्टीट्यूट, तत्र सांख्य सप्तति वृत्तिः इति नाम्ना ग्रन्थद्वयम् उपलब्धम्। आदौ कैश्चित् चिन्तितं समाना वृत्तिः, किन्तु अनन्तरं दृष्टं वृत्तिद्वयम्। किन्तु आश्चर्य विस्मयकरमिदम्, उभयत्र वृत्त्योः अपि ग्रंथकारस्य वृत्तिकारस्य नाम न लभ्यते। अतः सांख्यकारिका सांख्य सप्तति वृत्तिः प्रथमा, सांख्य सप्तति वृत्तिः द्वितीया इति नाम्ना तयोः वृत्त्योः संपादनं कृतं केनचित् वैदेशिकेन विदुषा। अतः सांख्य सप्तति वृत्तिद्वयम् एतद्द्वयमपि प्रकाशितं वर्तते। एतावत्पर्यन्तं विचारिताः सर्वाः टीकाः अत्यन्तं प्राचीनाः सन्ति। स्पष्टं ज्ञायते एव, कुत्रचित् ग्रन्थकाराणामपि विषये स्पष्ट परिचयः न लभ्यते, कुत्रचित् ग्रन्थकारः कः इत्येव न ज्ञायते। किन्तु सांख्यकारिका ग्रन्थस्य अत्यन्तं जनप्रियता एतेन दृश्यते। यद् अर्वाचीनाः अपि विद्वांसः काले काले अस्या विविधाः टीकाः रचितवन्तः, सम्प्रति अपि रचयन्ति। अतः अत्यन्तं समीपकाले रचितानां टीकानां विषये मया अत्र उल्लेखः न कृतः, किन्तु किञ्चित् इतः 50 वर्षेभ्यः पूर्वं, 70 वर्षेभ्यः पूर्वं, 100 वर्षेभ्यः पूर्वं याः टीकाः रचिताः तासां विषये किञ्चिदिव मया अत्र उपस्थापनं क्रियते। सांख्य रमणीया इति नाम्ना काचित् टीका कुरुगंटी वेंकटरमण शास्त्री महोदयेन विरचिता। सांख्य रमणीया इति टीका अत्यन्तं सरल भाषया एषा टीका वर्तते। यद्यपि बहुभ्यः कालेभ्यः बहु कालात् पूर्वं रचिता इति कृत्वा तत्कालदृष्ट्या भाषायाः सारल्यमस्ति चेदपि इदानीन्तनकालदृष्ट्या किञ्चित् काठिन्यम् अनुभूयेत। अथापि सांख्यतत्त्वकौमुद्यादिषु यादृशी भाषा उपयुक्ता तदपेक्षया अस्याः भाषायाः सारल्यमस्ति। निर्णय सागर मुद्रणालयतः मुंबई स्थित अत्यन्तं प्रसिद्धः मुद्रणालयः बहवः ग्रन्थाः ततः प्रकाशिताः मुद्रिताः आसन्। ततः विद्वत्तोषिणी नाम्नी काचित् टिप्पणी, एषा पूर्ण टीका नास्ति, यत्र कुत्रचित् अत्यन्तं लघ्वक्षरैः किञ्चिदिव स्वकीयं मतम् उपस्थापितं बालरामोदासीन महाराजेन। अयं कश्चन यतिवरः महामण्डलेश्वरः आसीत्, तेन विद्वत्तोषिणी नाम टीका टिप्पणी विरचिता। नाम्ना एव ज्ञायते अत्र विदुषां तोषाय एव एभिः यतिपादैः इयं टिप्पणी रचिता। अतः तत्र अत्यन्तं विचारस्य गाम्भीर्यं परिलक्ष्यते। सामान्यतः सांख्यतत्त्वकौमुदी ग्रन्थेपि ये पूर्वपक्षाः न उपस्थापिताः तादृशानामपि पूर्वपक्षाणाम् उपस्थापनं कृत्वा तद्विषये विस्तरेण चर्चा विहिता वर्तते। किन्तु भाषायाः अपि काठिन्यमस्ति, विषयस्य अपि गाम्भीर्यमस्ति। अनन्तरम् अत्रैव वङ्गप्रदेशे लब्धजन्मा विद्वद्वरः पञ्चानन तर्करत्न महोदयः। एते महोदयाः 18 पुराणानां रामायणस्य च वङ्गभाषायाम् अनुवादम् अकरोत्। अपि च विविध शास्त्रेषु संस्कृत भाषया एव विविध ग्रन्थान् प्रणीतवान्।
अन्यः अस्य महोदयस्य विशेषः अयम्, एतेन महोदयेन वेदान्तस्य किंचित् अपरं प्रस्थानम् उपस्थापितम्। इदानीं वयम् अद्वैतं, द्वैतं, विशिष्टाद्वैतं, शुद्धाद्वैतं, द्वैताद्वैतम् एवं विधं विविध वेदांत प्रस्थानानि वयं शृणुमः। अनेन शक्ति प्रस्थानम् इति वेदान्तस्य उपस्थापितं। यथा शिवः एव परमः इति वदन्तः शैवाः सन्ति, तथैव शक्तिरेव परमा इति वदन् शाक्तः अयमासीत्। वस्तुतः परंपरया प्रस्थानस्य उपस्थापनं नाम तेन ब्रह्मसूत्राणां श्रीमद्भगवद्गीतायाश्च शक्ति भाष्यम् इति नाम्ना भाष्यमेव पृथक् रचितम्। तादृशेन एतेन महोदयेन सांख्य दर्शनस्य ग्रन्थद्वयं विरचितम्। एकमस्ति सांख्य तत्व कौमुद्याः टीका, तस्याः टीकायाः पूर्णिमा इति नामकरणं कृतम्। पंचानन तर्करत्नेन प्रणीता पूर्णिमा टीका। अपि च उपलभ्यमानानां सांख्य सूत्राणां, येषां विषये वयम् अग्रे विचारं करिष्यामः, सांख्य सूत्राणाम् उपरि अपि किञ्चित् स्वोपज्ञं व्याख्यानं एभिः महोदयैः रचितम्। अत्र तु सांख्यकारिकायाः अथवा एवं वक्तव्यं तत्त्वकौमुद्याः टीका, सांख्य तत्त्वकौमुद्याः टीका पूर्णिमा। अतः सांख्यकारिका संबद्धा अस्ति इति कारणेन अत्र सूच्याम् इदम् उपस्थाप्यते। अत्यन्तं प्रसिद्धा टीका, विद्वत्सु अत्यन्तं विमृष्टा वर्तते, युक्तिदीपिका इति नाम्ना काचन टीका। एषा टीका अज्ञातकर्तृका वर्तते। कुत्रचित् अस्य यः पाठः लभ्यते सोऽपि पाठः क्वचित् खण्डितः भवति, किन्तु अत्यन्तं विस्तृतटीका वर्तते। विचारस्य गाम्भीर्यमस्ति। एतदस्माभिः अत्र उपस्थापितं, किन्तु वस्तुतः एषा टीका पूर्वमेव उपस्थापिता भवेत्। युक्तिदीपिकायाः अपि कर्ता न ज्ञेयते, कः कृतवान्। अत्यन्तं प्राचीना टीका वर्तते, अतः प्राचीनटीकासु एव इयं टीका अन्तर्भवति। वस्तुतः एतत् पूर्वमेव मया वक्तव्यमासीत्। युक्तिदीपिका टीकायाः विषये बहुभिः शोधकर्तृभिः बहुविधः शोधः कृतः। अत्यन्तं विस्तृता टीका अस्ति। विचारस्यापि अत्यन्तं गंभीरता वर्तते। अत्यन्तं प्रसिद्धा टीका च वर्तते। अपि च अस्य युक्तिदीपिका टीकायां सांख्यदर्शनस्य परंपरा विषये अपि अस्माभिः किञ्चित् विस्तरेण चर्चा उपलब्धा। तत् अस्माभिः ह्यः एव विचारितम्। सारबोधिनी इति नाम्ना शिवनारायण शास्त्री महोदयेन प्रणीता काचित् टीका वर्तते। सारबोधिनी टीका सामान्यतः सरल भाषया रचिता। अत्यन्तं प्रौढ़ विचाराः अत्र न उपस्थापिताः। सामान्यतः एषा टीका उपस्थापिता। नाम सांख्यकारिकाणाम् अत्यन्तं सरलतया अर्थबोधः, केवलं कारिकाणाम् अर्थबोधः। तत्र पूर्वपक्षादि उपस्थापनम् अत्र बहुधा नास्ति इति अस्या ग्रन्थस्य अथवा अस्या टीकायाः विशेषः। कृष्णनाथ न्याय पंचानन भट्टाचार्यः इति कश्चित् वङ्गीयः विद्वान्, वङ्गप्रदेशे लब्धजन्म, आवरणवारिणी इति नाम्ना कामपि टीकां प्रणीतवान्। बहुपूर्वं, शताद्वर्षेभ्यः पूर्वम् एषः ग्रन्थः प्रकाशितः आसीत्। अयं यः प्रकाशितः ग्रन्थः तत्र तत्त्वकौमुदी सहितः वर्तते। साक्षात् यथा मया उक्तं पूर्णिमा टीका साक्षात् कारिकायाः नास्ति, तत्त्वकौमुद्याः टीका तथैव आवरणवारिणी इति टीका अपि साक्षात् कारिकाणां नास्ति, अपि च सांख्यतत्त्वकौमुद्याः एव टीका। किन्तु पूर्णिमा टीकायां न्यायशैलीम् उपयुज्य प्रायः सांख्यतत्त्वकौमुद्याः विस्तरेण विचारः उपस्थापितः।
आवरणवारिण्यामपि न्यायशैली एव उपयुक्ता वर्तते, किन्तु तत्र पूर्णिमा इव बृहत् कायः नास्ति, अक्षराणि स्वल्पानि सन्ति, अत्यन्तं सारगर्भाणि वचांसि वर्तन्ते, अध्येतुं योग्या अस्ति। विशेषतः येषां शास्त्रेषु प्रवेशः वर्तते अथवा शास्त्राध्ययने रुचिः अस्ति, तैः एषा टीका अवश्यमेव द्रष्टव्या। ज्योतिष्मती इति नाम्ना रामशंकर भट्टाचार्य महोदयेन प्रणीता टीका मोतीलाल बनारसीदास इति तै प्रकाशन संस्थया प्रकाशिता वर्तते। प्रसिद्धा टीका अस्ति ज्योतिष्मती इति, सरला वर्तते, सामान्यतः सरल टीका वर्तते। अयं यः ग्रन्थः प्रकाशितः सोऽपि हिंदी अनुवादेन सह प्रकाशितः, अतः परिचितिः अपि वर्तते अस्य ग्रन्थस्य। अपि च स्वामिनारायण संप्रदाये कश्चन विद्वान् श्रीकृष्ण वल्लभाचार्यः इति, एतेन महोदयेन सांख्यकारिकाणां किरणावली इति नाम्ना काचित् व्याख्या रचिता। सापि टीका अत्यन्तम् अर्वाचीना वर्तते, प्रकाशिता च अत्यन्तम् अर्वाचीना, नाम अत्यन्तं कालात् पूर्वं न, प्रायः 50 वर्षेभ्यः पूर्वं रचिता टीका। एषा टीका अपि अत्यन्तं विस्तृता वर्तते। अपि च परमतखण्डनं यद्यपि बहुधा नास्ति, किन्तु तत्त्वकौमुद्यां ये विषयाः उक्ताः तेषां विषयाणां किञ्चित् विस्तरेण चर्चा, कारिकाणाम् अर्थः विस्तरेण अत्र विचारितः वर्तते। विविध पदार्थानां विषये किञ्चित् विस्तरेण चर्चा, विविध पदार्थाः इत्युक्ते 6 पदार्थाः अस्माभिः अत्र पूर्वम् उक्ताः, 25 तत्त्वानि उक्तानि, तेषां विषये दार्शनिकदृष्ट्या अत्यन्तं विस्तरेण चर्चा अस्यां टीकायाम् उपलभ्यते इति अस्याः टीकायाः विशेषः। एवं मया सामान्यतः अवलोकिताः इमाः तत्र 15 टीकाः अथवा वृत्तयः। इतोपि अन्याः टीकाः बह्व्यः सन्ति, अवश्यं स्युः, मया न अधीताः न च दृष्टाः मम सामर्थ्यस्य अभावात्। सामान्यतः एतासां टीकानां तत्र तत्र मया किञ्चिदिव दर्शनं कृतं वर्तते। अतः सांख्यकारिकायाः एवं व्याख्यान परंपरां दृष्ट्वा ज्ञातुं शक्यते यत् अस्याः ग्रन्थस्य अथवा आसां कारिकाणां कीदृशं जनप्रियत्वं लोकप्रियत्वं पूर्वमारभ्य वर्तते इति। इदानीं सांख्य दर्शनस्य सांख्यकारिकातिरिक्ताः अपि केचित् ग्रन्थाः उपलभ्यन्ते। एतावत्पर्यन्तम् आलोचितेषु अस्माभिः किञ्चित् विशिष्टं नाम न आलोचितं, तद् नाम भवति विज्ञानभिक्षुः। अयं विज्ञानभिक्षु महोदयः योगशास्त्रस्य सांख्यशास्त्रस्य च टीकाकर्ता वर्तते। योगशास्त्रे योगवार्तिकमिति नाम्ना एभिः व्यासभाष्यस्य, योगसूत्राणां व्यासभाष्यस्य टीका रचिता। अपि च सांख्यदर्शने एभिः एकं सूत्रभाष्यं रचितं। तत्र सूत्रभाष्यमेवं रचितं, तत्र उच्यते ग्रन्थकारेण प्रतिज्ञायते, नाम विज्ञानभिक्षुणा। तत्र एवमस्ति, कालार्कभक्षितं सांख्यशास्त्रं ज्ञानसुधाकरं कलावशिष्टं भूयोपि पूरयिष्ये वचोमृतैः इति। कालार्कभक्षितं सांख्यशास्त्रं ज्ञानसुधाकरं कलावशिष्टं भूयोपि पूरयिष्ये वचोमृतैः। एतत् कुत्र? सांख्य प्रवचन भाष्ये तेन प्रतिज्ञातम् इत्युक्ते एवं कथयन्ति विद्वांसः, सांख्य सूत्राणि इति पूर्वं पृष्टं सुरदीपेन।
सांख्य सूत्राणि केन प्रणीतानि तत्र प्रायः सांख्य सूत्रत्वेन संप्रति यानि सूत्राणि लभ्यन्ते तत् पंचशिखेन प्रणीतानि इत्येव सिद्धान्ततः वदन्ति। कपिल प्रोक्तानि सांख्य सूत्राणि आसन् वा न वा इत्यपि न ज्ञायते, स्यात् न वा स्यात्, किन्तु कारिकाकारोऽपि वदति पंचशिख एव, पंचशिखेन बहुधा कृतं तन्त्रमिति। भगवता पंचशिखेन एव अस्य प्रायः आदिमग्रन्थः रचितः स्यात् इति वक्तुं शक्यते। प्राचीन सांख्य शास्त्रस्य विवरणं तावत् अस्माभिः महाभारते भागवते च द्रष्टुं शक्यते। महाभारते विस्तरेण सांख्य सिद्धान्तस्य वर्णनमस्ति। श्रीमद्भागवते यत्र कपिलः स्वजनन्यै देवहूतये उपदेशं प्रयच्छति तत्र विस्तरेण सांख्य सिद्धान्तः प्रतिपादितः, किन्तु साक्षात् कपिलेन रचितः ग्रन्थः कोऽपि अस्माभिः नैव उपलभ्यन्ते। पूर्वमपि आसीदिति कदाचित् श्रूयते, कदाचित् ते वदन्ति ग्रन्थः नासीत्। सम्प्रति सांख्य सिद्धान्तस्य ये ग्रन्थाः लभ्यन्ते तेषु प्राचीनतमः पंचशिख प्रणीतः एव। अयं विज्ञान भिक्षुः यथा अस्माभिः पूर्वं विचारितं तत्र तत्र कानिचन सूत्राणि ग्रन्थान्तरेषु आसन् प्रायः, अथवा खण्डितः ग्रन्थः आसीत्, तस्य पूरणं कृत्वा एकं सूत्राणि अपि स्वयं रिकन्स्ट्रक्ट् कृतवान्, अपि च तस्य भाष्यं प्रणीतवान्। तस्य सांख्य प्रवचन भाष्यम् इति नाम विज्ञान भिक्षुः। अपि च अत्यन्तं सारल्येन बालानां सुखबोधाय इति यथा उच्यते तद्वत् सांख्य सिद्धान्तस्य ज्ञानार्थं सांख्य सारः इति नाम्ना एकं ग्रन्थं प्रणीतवान्। दौर्भाग्यात् यथा सांख्य कारिकायाः प्रचलनमस्ति तथा सांख्य सारस्य पठन पाठन परंपरायां प्रचलनं न दृश्यते, किन्तु विज्ञान भिक्षोः एतद् ग्रन्थद्वयम् उपलभ्यते। सांख्यस्य यानि सूत्राणि इति उच्यते तत् तस्य वस्तुतः तत्व समास सूत्रम् इति नाम। तस्य कर्ता कः? पंचशिखः इति केचन वदन्ति। कर्तृत्वं तस्य इति न ज्ञायते इति अपरं मतम्। अतः तत्व समास सूत्राणि अपि लभ्यन्ते, किन्तु तस्य ग्रन्थस्य टीका अथवा व्याख्यान सहितम् उपलभ्यते। तस्य ग्रन्थस्य व्याख्यानद्वयं दृष्टमस्ति। एकं तु भावगणेशः इति न चिन्तनीयं, तत्र तस्य भावागणेशः इत्येव नाम। भावागणेश विरचितं सांख्यतत्त्व याथार्थ्यदीपनम् इति एकं व्याख्यानं। सर्वोपकारिणी टीका इति अपरा टीका तत्त्वसमास सूत्रस्य। अस्य कः कर्ता इति न ज्ञायते, किन्तु मंगलाचरणे कुत्रचित् गुणवशं वदः इति वदति। टीकां करोति गुणवशं वदः इति प्रयोगः अस्ति। इदानीम् अयं गुणवशं वदः तस्य नाम आसीत् इति वा, गुणानां वशं वदः इति तद् विशेषणम् इति वा तत् न ज्ञायते, किन्तु सर्वोपकारिणी इति तस्याः टीकायाः नाम इति तु मंगलाचरणे स्पष्टीकृतम्। अतः सर्वोपकारिणी टीका अस्माभिः काचित् तत्त्वसमाससूत्रस्य लभ्यते। एवं कारिकातिरिक्ताः मौलिकग्रन्थाः इमे सन्ति। श्वः वयं साक्षात् सांख्यकारिका ग्रन्थस्य तत्र किं पठनम् आरप्स्यामहे। सम्प्रति यदि केनापि किमपि प्रष्टव्यमस्ति चेत् पृच्छन्तु। महोदय, सहस्रवर्षात्मकं सत्रं कुत्र भवति स्म? बहुत्र एवं श्रूयते। शाकवार्षिकं सत्रं, सहस्रवार्षिकं सत्रम् इत्यादीनि बहुविधानि सत्राणि मीमांसायामपि नाम ब्राह्मणेषु अपि उपदिष्टानि सन्ति। तत्र तत्र ग्रन्थेषु अपि उल्लेखः लभ्यते। तत्र एवं भवति स्म, सहस्रवर्षपर्यन्तम् एतत् सत्रं प्रचलिष्यति इति कृत्वा संकल्प्य तत्र सत्रम् आरभ्यते।
तत्र अवश्यमेव कश्चन एकः एव जनः सहस्रवर्षं जीवित्वा तत् पूरयति इति नास्ति परम्परा। तत् यः आरभते ततः अग्रे अन्यः कोऽपि तद् निर्वर्तयति एवं रूपेण, किन्तु सहस्रवर्षात्मकं सत्रं तत्र प्रचलति इति प्रचारः भवति स्म। बहवः तत्र आगत्य एवं तत्र आनुषङ्गिकरूपेण एवं शास्त्रचर्चादि विषयाः अपि तत्र प्रचलन्ति स्म इति श्रूयते। शातवार्षिकसत्रं, सहस्रवार्षिकसत्रम् एवं रूपेण एतानि सत्राणि प्रचलन्ति स्म। अस्तु महोदय। कस्यचित् अन्यस्य यदि प्रश्नः नास्ति तर्हि अत्रैव उपसंहरामः। श्रीमान् षष्टितन्त्रम् इति ग्रन्थः अस्ति वा? तथा षष्टितन्त्रम् इति तन्नाम्नि ग्रन्थः नास्ति, किन्तु षष्टिपदार्थानि तत्र, षष्टिपदार्थाः तत्र विचार्यन्ते इति कृत्वा सांख्यदर्शनस्य एव षष्टितन्त्रम् इति नामान्तरम्। एवम्। महोदय श्रूयते वा? श्रूयते। तत्र तत्त्वसमासः इति ग्रन्थः कपिलस्य आसीत् इति मतम् उचितम् उत अनुचितम्? कुत्रचित् लभ्यते। तत्त्वसमाससूत्रम् इति कपिलेन विरचितम् इति वदन्ति केचन, किन्तु समस्या तत्र इयं वर्तते, यदि अयं ग्रन्थः कपिलविरचितः इति स्वीक्रियते, स च पूर्वं तथैव सम्प्रदाये प्रचलनं स्यात्, तर्हि वाचस्पतिमिश्रादयः कारिकां त्यक्त्वा तस्यैव ग्रन्थस्य व्याख्यानं कृतवन्तः स्युः। यतः कपिलापेक्षया प्रामाणिकतरः अन्यः न स्यात्, तैः तादृशस्य ग्रन्थस्य अनादरं कृत्वा, अनादरः इति नास्ति, तं ग्रन्थं विहाय कारिकाग्रन्थस्य व्याख्यानं कृतमिति कृत्वा प्रायः तत्त्वसमाससूत्रं कपिलप्रणीतं न स्यादिति विभाव्यते। अपि च यथा अस्माभिः पूर्वस्मिन् दिनेपि चर्चितमासीत्, सांख्यकारिकाग्रन्थस्य वैदेशिकभाषायाम् अनुवादः जातः बहु पूर्वमेव, इदानीं न। चीनी भाषायां, चैनीस् भाषायाम् अनुवादः, मान्दारिन् भाषायाम् अनुवादः कृतः अस्ति। तत्काले तत्त्वसमाससूत्रमपि अवश्यमेव प्राप्तं स्यात्। तर्हि किमर्थं तत्त्वसमाससूत्रं त्यक्त्वा अत्यन्तं प्रामाणिकं कपिलप्रणीतं ग्रन्थं त्यक्त्वा सांख्यकारिकाग्रन्थस्य अनुवादं कश्चन कुर्यात् इति प्रश्नः भवति। तस्मात् प्रायः तत्त्वसमाससूत्राणि कपिलप्रणीतानि इति विदुषां तत्र सम्मतिः नास्ति। विदुषाम् इत्युक्ते यथा इदानीं गोपीनाथ कविराज महोदयाः सन्ति, अथवा हरिहरानन्द आरण्यस्वामिनः सन्ति। तत् मया पूर्वस्मिन् दिने आलोचितमासीत्। सांख्यपरम्परायाम् एकः एव मठः, आश्रमः वर्तते। तस्य आश्रमस्य स्वामी आसीत् हरिहरानन्द आरण्य महाराजः। तैः अपि बहवः ग्रन्थाः प्रणीताः, कपिलस्य विषयेपि बहुधा चर्चितं, किन्तु तैरपि प्रायः तत्त्वसमाससूत्रं कपिलेन प्रणीतम् इति प्रायः न स्वीकृतम्। तस्मात् एवम् अस्माभिः चिन्त्यते कपिलप्रणीतं न स्यात्। अस्तु महोदय, धन्यवादः। नाम इतोपि एकः प्रश्नः अस्ति। भवता उक्तं यत् जयमङ्गला या टीका आसीत् तस्य प्रणेता शङ्कराचार्यः इति न केचित् वदन्ति। योगशास्त्रे अपि तत्र ग्रन्थद्वयं विद्यते, योगवार्तिकं किञ्च योगार्णवः। अत्र अपि शङ्कराचार्यस्य नाम दृश्यते। तर्हि अयं ग्रन्थकारः किञ्च जयमङ्गलाकारः स एव उत भिन्नः? प्रायः भिन्नः इत्येव वदन्ति। आदिशङ्कराचार्येण भगवता नाम
भाष्यकर भाष्यकारः भगवान् शङ्कराचार्यः एतेषां ग्रन्थानां प्रणयनं न कृतवान् स्यात् इति। एवं भवितुमर्हति अग्रिमकाले कश्चन शङ्कराचार्य नामधेयः अथवा शङ्कराचार्यत्वेन मठेषु शङ्करमठेषु ये शङ्कराचार्याः भवन्ति तेषु कश्चन रचितवान् इत्यपि भवितुमर्हति, किन्तु प्रायः आदिशङ्कराचार्याणां ग्रन्थः न भवति सः। अपि च आदिशङ्कराचार्याणां ग्रन्थावली या प्रकाशिता अग्रिमकाले तत्रापि एते ग्रन्थाः न दृश्यन्ते। अस्तु महोदय, धन्यवादः। महोदय, आसुरिः साक्षात् गुरुमुखादेव उपदेशं प्राप्तवान् वा? साक्षात् कपिलादेव उपदेशं प्राप्तवान् इति तु भागवते महाभारते सर्वत्र दृश्यते खलु। अस्तु महोदय, धन्यवादः। आचार्य, पदार्थज्ञानेन मुक्तिः इति अर्थः अत्र आनेतुं शक्यते वा? एवं षष्ठी पदार्थानां ज्ञानेन मुक्तिः भवति इति कुत्रापि उच्यते वा? अत्र साङ्ख्ये कुत्रापि षष्टि पदार्थानां ज्ञानेन मुक्तिर्भवति इति साक्षात् न उच्यते, किन्तु एवम् उच्यते तत् मौलिकार्थाः दश सन्ति। मौलिकार्थानां दशानां ज्ञानम् इत्युक्ते व्यक्ताव्यक्तज्ञ विज्ञानं तत्र द्वितीयकारिकायामेव वदिष्यति। तद्विपरीतश्रेयान् व्यक्ताव्यक्तज्ञ विज्ञानात् इति। इत्युक्ते मोक्षस्य साधनं तावत् व्यक्ताव्यक्तपदार्थेभ्यः चेतनस्य पुरुषस्य पार्थक्य ज्ञानं, तत्र तु संशयः नास्ति। इदानीम् अवशिष्टा ये 50 पदार्थाः सन्ति तेषां 50 पदार्थानां मोक्ष किं प्रतिबन्धकत्वमस्ति। अतः तज्ज्ञानेन मोक्ष प्रतिबन्ध अपसारणेन व्यक्ताव्यक्त मौलिकार्थानां दशानां ज्ञानेन व्यक्ताव्यक्तज्ञ विज्ञानं भवति, तेन मुक्तिः इत्येवं परंपरा। अतः एतेषां 50 पदार्थानां मोक्ष प्रतिबन्धकत्वमस्ति इति तु कारिकायामेव उच्यते। एवं स्पष्टं। महोदय, अभ्यासकार्यं कुत्र प्रेषणीयम्? तद्विषये उच्यते। इदानीम् अभ्यासकार्यं भवन्तः लिखन्तु। वयम् एकं गूगल फॉर्म दास्यामः भवतां कृते, ईमेल मध्ये भवतां कृते प्रेषयामः। तत्रैव अपलोड करिष्यन्ति, तन्नाम पीडीएफ रूपेण। एतत् प्रश्नद्वयम् इतोपि कांश्चन प्रश्नान् योजयित्वा सप्ताहान्ते एकं गूगल फॉर्म भवतां कृते दीयते। इदं पूर्वमेव मया प्रश्नाः उक्ताः येन कार्यस्य इदानीम् आरभ्य लेखनं भवद्भिः शक्यं भवेत्। अपि च एतेषां वर्गाणामपि तत्र वीडियो क्रियते, चित्रग्रहणं क्रियते, तदपि शीघ्रमेव अद्य एव रात्रौ अथवा श्वः तस्य अधिरोपणमपि भविष्यति अस्माकं विश्वविद्यालयस्य यूट्यूब वाहिन्यां। तत्रापि भवन्तः दृष्ट्वा अपेक्षितं तथ्यं संग्रहीतुं शक्नुवन्ति। अपि च भवतां सकाशे ग्रन्थाः यदि सन्ति तेषां ग्रन्थानामपि साहाय्यं स्वीकृत्य लेखितुं शक्नुवन्ति। यदत्र उक्तं तदेव लेखनीयमिति निर्बन्धो नास्ति। तर्हि अत्र समापयामः। ओम शांति शांति शांति। हरि ओम तत्सत्। श्री रामकृष्णार्पणमस्तु।
संस्थापकाय च धर्मस्य सर्वधर्मस्वरूपिणे अवतारवरिष्ठाय रामकृष्णाय ते नमः। रामकृष्णाय ते नमः।